चालू करू दादा. आवाज येतोय? ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ अष्टमोऽध्यायः. अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधि अधिभूते च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञ कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावो भवत्कारो विसर्गकर्मसंज्ञितः अधिभूतक्षरो भावपुरुषधीदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वरः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यप्रयाति समद्भावं याति नास्त्यत्र संशयः यं वापि स्मरन् भावं त्यजन्ते त्यजन्ते कलेवरम् तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिर्मामे वैश्य संशयम् अभ्यासयोगेन युक्तेन चेतसा नान्यगामिना परं पुरुषं दिव्ये याति पार्थानुचिन्तयन् कविं पुराणं मनुषासितारं सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यज्ञत्तयो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्गग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याध्यायात्मनं प्राणम् आस्थितो योगधारणम् अमित् ओमित्यकाक्षरं ब्रह्म व्याहरं मनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभपाथ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्रवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवना लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्राह्मणो विदुः रात्रियुगसहस्रान्तान् ते होरात्रविदो जनाः सहस्र अव्यक्ताद्व्यक्तयः सर्वा प्रभवत्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रगमे वश पार्थ प्रभवत्यहरागमे परस्तमास्तु भावोज्ञो व्यक्तो व्यक्तात् सनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति
अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धामं परमं मम पुरुषस्य पुरुषस्य परस्पार्थ भक्त्या लभ्यस्तवनन्यया यस्यान्तशान्तिभूतानि येन सर्वमिदं तमम् यत्र कालेन त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लषण्मासा उत्तरायणम् तत्र ये प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चन्द्रमासं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णो गति होते जगशत् शाश्वते मते एकया यान्तनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कञ्चन तस्मात् सर्वेषु कालेषु युक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां श्रीयोगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नामाष्टोऽध्यायः हरये नमः हरये नमः हरये नमः ओम श्रीकृष्णार्पणमस्तु